विष्णुरुक्रम नमो ब्रह्मणे हस्ते वायो तमेव प्रत्यक्ष ब्रह्मासि तमेव प्रत्यक्ष ब्रह्म वदिष्यामि सुखं वदिष्यामि सत्यं वदिष्यामि तन्मामवदु वक्तारमवदु अवदुवक्तारम् ॐ शान्ति शान्ति शान्तिः भद्रं कर्णे विसृणयावदेवाः भद्रं पश्येम यजत्राः श्रीरङ्गैः स्वस्तु भागम् विषेम देवहितं यदायुः स्वस्ति न इन्द्रो रुद्रस्रवा स्वस्ति न पूजा भवति कल्याणाद्गुदगाणिवासाय वसन्तवल्लभाय मङ्गलम् Subscribe to our channel by clicking the subscribe button. Click the bell button and enjoy the latest uploads from our channel.